ह्रीं श्रीं ऐं क्लीं सौः ॐ नमो भगवती श्रीमातङ्गेश्वरी सर्वजनमनोहारिणी सर्वमुखरञ्जनी क्लीं ह्रीं श्रीं सर्वराजवशङ्करी सर्वस्त्रीपुरुषवशङ्करी सर्वदृष्टमृगवशङ्करी सर्वसत्त्ववशङ्करी सर्वलोकवशङ्करी सर्वं मे वशमानज स्वाहा सौः क्लीं ऐं श्रीं ह्रीं ऐं स्वाहा ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इदं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति वसोर्धाराञ्जुहोति वसोर्मेधारा सति वा एषा होजते घृतस्य वा एन मेषा धारामस्मिन् लोके ब्रह्ममानोपतिष्ठत आद्येन जुहोदते जोगा आद्यन्ते जोगसोद्धाराते तथैवास्मै ते जोगवरुन्धे भोगामापे वसोद्धारा कामानेवावरुन्धे जङ्गामजेत प्राणानस्यान्नाद्यम् लघुपूर्णाहुतिमुहूर्तस्सु मुहूर्तोऽस्तु।